धिस्थितिभाजा नित्यं चित्ते निवृतिभाषां कलयन्ति सत्यज्ञानानन्दमयीं तां तनुरूपां गौरीमम्बामं चन्द्र क्षि महामि चन्द्रापीडानन्दितमन्दस्मितवक्त्रा चन्द्रापीडालं कृतनीला इन्द्रोपेन्द्राद्यर्चितां न गौरीमम्बा मम्बुरुहाक्षि महामिडे श्री गौ गौरिमम्बा मम्बुरुहाक्षि महामिडे आदिक्षान्तामक्षरमूर्त्या विलसन्ति भूते भूते भूतकदं रत्र ्रह्मानन्दमही तां तटिधाभा गौरीमम्बामं गुरुहाक्षि महामि गौरीमं भामं गुरुहाक्षि महामिरा दुर्लितविद्याविधिरन्ध्रं सौरं चन्द्राम् ज्वलिताङ्गी येयं सूक्ष्मा सूक्ष्मतनुस्तासु करूपा गौरी बम्बा मम् गुरुहाक्षी महावीरे गौरीमम्बाद्धो निष्कलये वो जगदिशः साक्षी यस्य सर्गविधौ संहरणे च विश्वत्राणक्रीडनलोलां शिवपत्नी गौरीरुहाक्षी महमीडे गौरीमम्बा मम्बुरुहाक्षी महमीडे गौरी जगदण्डं दंदंदं भूयो भूय भोयप्रादूरभूदु अत्यासाधन्त्रां व्रजताद्रौ विहरन्ति गौरी बुरुहाक्षी महमे गौरी बम्बमम्बुरुहाक्षी मममीडे यस्य मोतम क्रोधशिशेशं मणिमाला सूत्रे यद्वत्कापि चरण चाप्य चरण चा तवद्य क्षी महमीडे गौरी मम्बा मम्बरुहाक्षी महमीडे नाना नानादेशक्तिर्गदम्बवे भो वी व्याप्य क्रीडति एयं स्वयमेका कल्याणी कल्पलता गौरी मम् अम्बा मम्बुरुहाक्षी मम मीडे गौरी मम्बा मम्बुरुहाक्षी पुरुषाणाम् ईशामि म्बुरुहाक्षी महमीडे गौरी मम्बा मम्बुरुहाक्षी महमीडे प्रातकाले भावविशुद्ध प्रणिदाना नित्यं जल्पति गौरी ददशकन्याः

श्रीमत्परमसपरिव्राजकाचार्य श्री गोविंद भगवत् oh,